ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोस्तुते। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। परम सम्मान्याः अत्र संस्कृत भारतम् इति आमुखपटले सन्नद्धाः अस्माकं सुहृदः पूज्यवराः गुरवः अन्ये समुपस्थिताः विद्वांसः छात्रबान्धवाः भ्रातरः भगिन्यश्च सर्वादौ अत्र विलम्बेन आगतोऽस्मि। 8 एव कालः प्रारब्धः आसीत्, परन्तु तत्र नेटवर्क कारणात् तत्र दौर्बल्यम् आसीत्। एतस्मात् कारणात् विलम्बेन आगतोऽस्मि, तदर्थं क्षमां याचे। मान्याः, अद्य परमपावनः गुरुपूर्णिमायाः अवसरः वर्तते। अतः अद्य मां ये स्वपुत्रम् इव पाठितवन्तः गुरुचरणाः ते सर्वे पूज्याः। अतः तान् सर्वान् सश्रद्धं नौमि। मान्याः, अद्य वाक्यपदीयम् इति ग्रन्थस्य आरम्भकालः वर्तते। आदौ तत्र अयमपि आवश्यकः वर्तते यत् व्याकरणस्य का परम्परा वर्तते इति ज्ञानं भवेत्। महाभागाः, व्याकरणस्य तत्र न आगच्छति किं? नागच्छति, नागच्छति, लैव् नागच्छति। अत्र तु लैव् दर्शयति। तो आदौ का परंपरा वर्तते व्याकरणस्य, तस्मिन् विषये यदि चर्चयामश्चेत् व्याकरणस्य तिस्रः धाराः अतीव प्रचलिताः वर्तन्ते। प्रथमा धारा तत्र प्रक्रियायाः धारा वर्तते। व्याकरणशास्त्रे प्रक्रियायाः अतीव माहात्म्यं वर्तते। एषा प्रथमा धारा वर्तते। भगवता भाष्यकारेणोक्तं रक्षोहागमलघ्वसन्देहाः प्रयोजनम्। तत्र उहः विषये कथयति, न सर्वैः लिङ्गैः न च सर्वाभिः विभक्तिभिः वेदे मंत्राः निगदिताः। ते मंत्राः ते च अवश्यं यज्ञगतेन पुरुषेण यथा यथं विपरिणमयितव्याः। तान्नावैयाकरणः यथा यथं विपरिणमयितुं शक्नोति, तस्मात् अध्येयं व्याकरणम् इति।
किम किमपि दर्शा नहीं रहा है? हाँ आपका लाइव दिखा रहा है उसमें। हाँ और शो भी कर रहा है कि इतने लोग देख रहे हैं। नहीं, ये नहीं शो कर रहा है ना, इसलिए क्योंकि मैं बताऊं, मैं अभी खोली थी ना तो मदन मोहन झा ही आपके थे और 5-6 लोग थे उसपे संस्कृत। तो क्या करें, कंटिन्यू करें? अरे हर्ष को पूछिए, हर्ष से दिखा रहा है। नहीं भाई, अम्मा में भी नहीं आप शो कर रहे हैं। तब कहाँ से क्या हो रहा है? इस समय देखिए ना, ये मैं को बेटा हल्ला मत कर ऐमकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोस्तुते। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर, यादृशोऽसि महादेव तादृशाय नमो नमः। परम सम्मान्याः परमादरणीयाः तत्तच्छास्त्रेषु कृतभूरि परिश्रमाः निष्णाताः विद्वांसः ये खलु अत्र संस्कृत भारतम् इति आमुखपटले सन्नद्धाः। सुहृदः भ्रातरः भगिन्यश्च तत्र भवतां समेषां हृदयेन स्वागतं व्याहरामि। मान्याः अत्र आमुखपटलेऽस्मिन् संस्थापकैः आचार्यैः झावर्यैः गुरुभिः अहं चितः अहम अंगीकृतः तदर्थं तेभ्यः संस्थापकेभ्यः आचार्येभ्यः प्रोफेसर झावर्येभ्यः भूरिशः धन्यवादाः। मान्याः अयं प्रकल्पः नूनं संस्कृत छात्राणाम् अध्येतॄणां कृते महदुपकाराय भविष्यति इति आशास्महे। मान्याः अत्र आमुखपटलस्य संस्कृत भारतं यन्नाम संस्थापकैः अंगीकृतं तत् सार्थकमेव प्रतिभाति। संस्कृतं भारतम इति, तो संस्कृतं संस्कारयुक्तं भारतं भा प्रकाशः ज्ञानं भायां रतं भारतम अर्थात प्रकाशे सर्वदा निरतं सर्वदा सन्नद्धं सर्वदा समायुक्तं यत् आमुखपटलं वर्तते तत् आमुखपटलं संस्कृत भारतम इति वर्तते। सार्थकम एतदर्थं वर्तते अत्र व्याकरणादि दुरूह ग्रंथानां अध्यापनक्रमः अत्र नैरन्तर्येण दैनन्दिनं विद्वद्भिः प्रचाल्यते। अतएव
अयं प्रकल्पः अतीव उपकारकः अतीव लाभकरः वर्तते। तदर्थं ये अत्र प्रकल्पेऽस्मिन् सन्नद्धाः आचार्याः वर्तन्ते तेभ्यः सर्वेभ्यः भूरिशः धन्यवादाः। अस्तु, इदानीं स्वकीय विषयक्रमे आगच्छामः। यद्यपि पाठस्य आरम्भः गतदिवसे एव जातः, परन्तु काचित् बाधा समागता, अतएव तत् सः आरम्भः बहु सुदृढः नाभूत्। अतएव इदानीमेव आरम्भताम् अङ्गीकृत्य तत्र पाठस्य आरम्भतः एव चर्चां कुर्मः। मान्याः, वयं जानीमः यत् व्याकरणशास्त्रे तिस्रः धाराः प्रचलिताः वर्तन्ते। तत्र प्रथमा धारा प्रक्रियाधारा वर्तते, द्वितीया च परिष्कारधारा वर्तते, तृतीया च दर्शनधारा वर्तते। प्रथमा धारा प्रक्रियाधारा लघुसिद्धान्तकौमुदीमारभ्य सकाशिकादि सर्वे ग्रन्थाः प्रक्रियाधारायाः सन्नद्धाः ग्रन्थाः वर्तन्ते। प्रक्रियाधारा व्याकरणस्य महत्वाधायिका धारा वर्तते। यतोहि व्याकरणस्य प्रयोजनकथनावसरे आचार्याः पतञ्जलयः भगवन्तः पतञ्जलयः वदन्ति रक्षोहागमलघ्वसन्देहाः प्रयोजनम्। मान्याः, तत्र उहः खल्वपि इत्यस्मिन् विषये कथयन्ति न सर्वैः लिङ्गैः न च सर्वाभिः विभक्तिभिः वेदे मन्त्राः निगदिताः। ते मन्त्राः ते च अवश्यं यज्ञगतेन पुरुषेण यथा यथं विपरिणमयितव्याः। अतः तेन भगवदुक्तेन वाक्येन ज्ञास्यामः यत् प्रक्रियाधारा अतीव महत्वपूर्णा धारा व्याकरणशास्त्रस्य अन्यतमा धारा च वर्तते। तथैव द्वितीया धारा परिष्कारधारा। तस्यां धारायां शास्त्राणां यत् शास्त्रत्वं वर्तते तत् शास्त्रत्वं तया धारया एव तत्र सम्पाद्यते। कथं? यतोहि नैकत्र सूत्राणाम् अप्रामाण्यज्ञानानास्कन्दितबोधजने परिष्कारस्य तत्तच्छास्त्रस्य व्याख्यानस्य आवश्यकता अनुभूयते। तत्तच्छास्त्रस्य व्याख्यानस्य आवश्यकता अनुभूयते। यथा चतुर्दश सूत्रेषु एव णकारः
अनुबंधः द्विविधः वर्तते तत्र आशंका जायते यत् अणप्रत्याहारः कीदृशः अंगीकर्तव्यः तत्र विषये आचार्येण नागेशभट्टेन निगद्यते यत् यत्र कश्चन संदेहः भवति तत्र व्याख्यानादेव तस्य संदेहस्य निवृत्तिर्जायते। अतएव व्याख्यानादेव अर्थात व्याख्यानतो विशेष प्रतिपत्ति ही नहीं संदेहाद लक्षणम। अतः द्वितीया धारा परिष्कार धारा वर्तते सा धारापि अतीव महत्वपूर्णा आवश्यकी च धारा वर्तते। मान्याः तृतीया धारा भवति व्याकरणशास्त्रस्य सा धारा दर्शन धारा भवति। यतो हि आस्तिक तत्र आस्तिक जनानां सनातन धर्मावलंबिनां एकं महत्वपूर्णं उपलब्धि विषयः भवति मोक्ष इति। चतुर्विध पुरुषार्थः तत्र शास्त्रकारैः भण्ड्यते। तत्र धर्म अर्थ काम मोक्ष इति। अतः मोक्ष प्राप्त्यर्थं सर्वे सनातन धर्मावलंबिनः प्रयासरताः भवन्ति। अतः वैयाकरणाः अपि मोक्ष प्राप्त्यर्थं तादृशम् एव तत्र प्रयासं कुर्वन्तः भवन्ति। अतएव वैयाकरणानामपि मोक्ष प्राप्तिः भवेत् तदर्थं एषा तृतीय धारा दर्शन धारा समागच्छति। दर्शन धारायाः महत्वपूर्णः अयं कश्चन विशिष्टः ग्रन्थः वर्तते वाक्यपदीयमिति। अस्य ग्रन्थस्य ग्रन्थकर्तारः आचार्याः भर्तृहरयः भवन्ति। अस्तु, अत्र अस्मिन् प्रकरणे प्रकरणग्रन्थे प्रथमं त्रीणि काण्डानि भवन्ति। तद्विषये चर्चयामः। तत्र प्रथमं काण्डं यद्वर्तते तत्काण्डं भवति ब्रह्मकाण्डमिति। ब्रह्मपदेन अत्र शब्दब्रह्म इति अङ्गीक्रियते वैयाकरणैः। तदेव पदकाण्डस्य वाक्यकाण्डस्य मौलिकमपि वर्तते, मूलभूतमपि वर्तते, बीजतत्त्वमपि वर्तते। अतएव आदौ ब्रह्मकाण्डं वर्तते। द्वितीयं यत् काण्डं वर्तते तत् पदकाण्डं वर्तते। तत्र व्याकरणशास्त्रे पदत्वं पारिभाषिकं भवति। तत् पदत्वं किं वर्तते तद्विषये शास्त्रम् आगच्छति। सुप्तिङन्तं पदं सुबन्तं तिङन्तं एतदन्यतरं यद्वर्तते तदेव पदत्वं लभ्यते। अतः सुप्तिङ इति सुबन्त तिङन्त इति पदार्थेन ज्ञातो भवति। अस्तु, अग्रे पुनः पदानन्तरं तृतीयं यत् काण्डं भवति तत्काण्डं भवति वाक्यकाण्डमिति। वाक्यत्वमपि किं वर्तते, कीदृशं वर्तते, तदा वाक्यविषये
अनेकविधलक्षणानि भाष्यकृद्भिः कृतानि वर्तन्ते। यदि समेषां वाक्यलक्षणानाम् एकत्र समावेशः अन्विष्यते चेत् तत्सर्वं समाहृत्य दन्ते तिङ् सुबन्तचयो वाक्यं क्रिया वा कारकान्विता। तिङन्तानां चयः वाक्यं भवति, सुबन्तानां चयः वाक्यं भवति। क्रियया सहितं यत् एक तिङ् वाक्यम् इत्यादिकं यद् वर्तते तदपि वाक्यं भवति। अनेन प्रकारेण तत्र वाक्यस्य स्वरूपम् आगच्छति। अत्र ग्रन्थे वाक्यपदीये तत्र पदानां वाक्यानां स्वरूपकथनं तथा अर्थकथनमपि वर्तते। अनेन प्रकारेण एतत् त्रिविधं काण्डं विभजितं वर्तते। अस्तु, इदानीम् एतद् विषये चिन्तयामः यत् आदौ ब्रह्मकाण्डं वर्तते, द्वितीयञ्च पदकाण्डं वर्तते, तृतीयञ्च वाक्यकाण्डं वर्तते। ब्रह्मकाण्डं यद् वर्तते तत् अक्षरात्मकं ब्रह्म, शब्दतत्त्वं ब्रह्म वर्तते। तत्तु शब्दात्मकम् एव, पदमपि वर्तते, वाक्यमपि वर्तते। अतएव पदस्य वाक्यस्यैव अत्र स्वरूपनिर्धारणम् अथवा विशिष्टकथनम् अस्मिन् ग्रन्थे समुपलभ्यते। अतएव तत्र वाक्यस्य पदस्य अनयोः विशिष्टं व्याख्यानम् आचार्यैः क्रियते। परन्तु तत्र द्वितीयक्रमे पदकाण्डम् आगच्छति, तृतीयक्रमे च वाक्यकाण्डम् आगच्छति। परन्तु शास्त्रकारैः कृद्भिः तत्र आचार्यैः भर्तृहरिभिः ग्रन्थस्य नाम निगद्यते वाक्यपदीयमिति। पदं पूर्वं भवितव्यं, द्वितीयक्रमे वाक्यं भवितव्यं। परन्तु आचार्यैः वाक्यस्य पूर्वप्रयोगं कृत्वा वाक्यपदीयमिति ग्रन्थस्य नाम अङ्गीकृतं। तद्विषये आचार्याः चिन्तयन्ति, वदन्ति च। अत्र वैयाकरणानां निकाये वाक्यस्य प्राधान्यं भवति, वाक्यं प्रधानं भवति। अतएव वाक्यप्रधान कथनसन्दर्भे वैयाकरणभूषणसारे आचार्येण कौण्डभट्टेन निगद्यते वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः। नागेशभट्टाः अपि वदन्ति, निगदन्ति यत् तस्यैव लोके अर्थबोधकत्वात् तेनैवार्थसमाप्तिश्च। अतएव वाक्ये तत्र प्रमुखत्वं वर्तते। प्रमुखत्वात् वाक्यस्य पूर्वप्रयोगः। अतएव वाक्यपद इति स्वरूपम् आगच्छति। तदनन्तरं तत्र शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्छः इत्यनेन शास्त्रेण तत्र छः प्रत्ययः भवति। वाक्यं च पदं च इति वाक्यपदे ते अधिकृत्य कृतं यत् प्रकरणं वर्तते तत् वाक्यपदीयम्। तो शिशु क्रन्दयमसभद्वन्द्वेन्द्रजननेभ्यश्छः इत्यनेन शास्त्रेण तत्र छ प्रत्ययः भवति। आयने ईनि इयः फढ ख छगां प्रत्ययादीनाम् अनेन शास्त्रेण तत्र छ इत्यस्य
इय भवति तदा वाक्यपदीय प्रकरण इति तत्र प्रधानं वर्तते अथवा तस्य विशेषणं वर्तते। अतएव अत्र नपुंसकत्वं भवति, तदा ग्रन्थस्य नाम वाक्यपदीयमिति भवति। अस्तु, वाक्यपदीयमिति ग्रन्थस्य नाम अभूत्। अग्रे अयं विशिष्टः क्रमः आगच्छति यत् अनुबन्धस्य कथनम् आवश्यकं भवति। यदि अनुबन्धस्य कथनं न स्यात्, अनुबन्धस्य तत्र सिद्धिः न स्यात् चेत् ग्रन्थस्यैव तत्र प्रशस्तत्वं नागच्छति। अतएव कथयति कैश्चित् आचार्यैः विशेषाधिकारी च सम्बन्धश्च प्रयोजनं विना अनुबन्धं ग्रन्थादौ मंगलं नैव शस्यते। मंगलाचरणानन्तरमपि ग्रन्थस्य तत्र प्रशस्तत्वं नागच्छति यावत् विषय अधिकारी संबंध प्रयोजन अनेन प्रकारेण चतुर्विध अनुबन्धस्य तत्र सिद्धिर्न भवति। अत्रापि अनुबन्धस्य चर्चा आचार्यैः कृता। विषयः कः? तदा अग्रे चतुर्विंशः पंचविंशः या कारिका ब्रह्मकाण्डस्य वर्तते, तया कारिकया अथवा ताभ्यां कारिकाभ्यां विषयस्य कथनं वर्तते। तत्र अतएव व्याकरणस्य एकं नाम अष्टपदार्थी इति भवति, यतोहि तत्र अष्टपदार्थानां परिचर्चा वर्तते। ते पदार्थाः के? तदा कथयति अपोद्धार पदार्था ये चार्थास्थितलक्षणा अनमाख्येयाश्चे शब्दाः ये चापि प्रतिपादकाः कार्यकारणभावेन योग्यभावेन च स्थितिः धर्मे च प्रत्यये चांगम संबंधाः साध्वसाधुषु। अनेन प्रकारेण अष्ट पदार्थानां तत्र परिचर्चा वर्तते। अनेन एतत् सर्वं स्वरूपं पदार्थस्य वर्तते। तदेव अस्मिन् व्याकरणशास्त्रे विषयत्वेन वर्तते। विषयः अधिकारी कः भवति चेत् कथयति अधिकारी जिज्ञासवः ये वर्तन्ते ते अधिकारिणः वर्तन्ते। संबंधः वस्तुतः प्रयोजनं संबंध प्रयोजनं तो प्रयोजनं यद् वर्तते तत् पारंपर्येण मोक्ष एव वर्तते। पारंपर्येण प्रयोजनं मोक्ष एव वर्तते। कथं पारंपर्येण वर्तते अग्रे चर्चयामः। तो विषय अधिकारी संबंधः कीदृशः? तो हेतुमद्भावः संबंधः भविष्यति। हेतुः हेतुमच्च तत्र शब्दज्ञानं हेतुः वर्तते। हेतुमत् मोक्षप्राप्तिः। अनेन प्रकारेण हेतुः मोक्षप्राप्तिः हेतुमत् अयं ग्रन्थः वर्तते। अनेन प्रकारेण तत्र हेतुमद्भावः सम्बन्धः समायाति। प्रयोजनम् अस्माभिः उक्तमेव मोक्ष इति प्रयोजनत्वेन आगच्छति। प्रयोजनं पारंपर्येण मोक्ष एव। कथं पारंपर्येण? यतोहि ब्रह्मणः यत् स्वरूपं वर्तते तद्विविधं वर्तते। घटपटादिरूपेण यत् स्वरूपम् आगच्छति तत् मायोपहितं चैतन्यमेव वर्तते। घटपटादिरूपेण यत् प्रकाशमानं ब्रह्म वर्तते तत् मायोपहित चैतन्यं वर्तते। तो एकं ब्रह्म
मायोपहित चैतन्यम यत स्फोटाख्यम वर्तते शब्द तत्व रूपम वर्तते द्वितीयंच अनुपहितम चैतन्यम विशुद्धम चैतन्यम तुरीयम चैतन्यम यत तत्र वेदांत शास्त्रे प्रथितं वर्तते तत् ब्रह्म वर्तते। यत स्फोटाख्यम शब्द ब्रह्म वर्तते तस्य ब्रह्मणः साक्षात्कारः व्याकरणेन व्याकरणशास्त्रेण शब्दानुशासनेन भवति। द्वितीयं यद् वर्तते अनुपहितं चैतन्यं विशुद्धं चैतन्यं तुरीयं चैतन्यञ्च तस्य साक्षात्कारः तत्त्वमसि इत्यादि यत् वाक्यं वर्तते आगमे प्रथितं वाक्यं वर्तते तेन आगमेन तत्र लक्षणया तस्य अनुपहितस्य चैतन्यस्य ब्रह्मणः साक्षात्कारो भवति। यत् आगमेन साक्षात्कारः आगमेन साक्षात्कार विषयं ब्रह्म वर्तते अनुपहितं चैतन्यं तुरीयं चैतन्यं तदपि तत्र शब्द द्वारैव तत्र तस्य साक्षात्कारः ज्ञानं भवति। यतोहि छन्दः आगमः वेदः इति पर्यायवाचिनः शब्दाः वर्तन्ते। वेदः शब्दराशिः, तो वेदे शब्दानामेव तत्र राशिः वर्तते। अतः शब्दज्ञानम् अन्तरा तस्य तेषां छन्दसां वेदानां ज्ञानं भवितुं नार्हति। अतः वेदानां ज्ञानार्थं शब्दस्य महती आवश्यकता वर्तते। अतएव शब्दानां ज्ञानं व्याकरणेन भविष्यति। तदनन्तरं तत्शब्दज्ञानानन्तरं यत् छन्दसां कथितं प्रथितं तुरीयं चैतन्यं ब्रह्म वर्तते अनुपहितं चैतन्यं वर्तते तस्य ज्ञानं भविष्यति। तत् यत् तुरीयं चैतन्यं ब्रह्म वर्तते तस्य साक्षात्कारादेव मोक्षप्राप्तिः भविष्यति। अनेन प्रकारेण क्रमः वर्तते। अतएव व्याकरणे साक्षात् ब्रह्म मोक्षप्राप्तिः नास्ति, साक्षात् मोक्ष प्रापणं न भवति, अपितु शब्द ज्ञानं भवति। तेन शब्द ज्ञानेन ब्रह्म साक्षात्कारो भवति। ब्रह्म साक्षात्कारानन्तरं मोक्ष प्राप्तिः भवति। अयं क्रमः वर्तते। अतएव तत्र कथयति अग्रे इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् इयं सा मोक्षमाणानाम् अजिह्माराज पद्धतिः। अथ च अग्रे पुनः कथयति तद्व्याकरणमागम्य परं ब्रह्माधिगच्छति। तो व्याकरणम् अथवा न सोऽस्ति प्रत्ययो लोके यशब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। तो शब्दज्ञानानन्तरमेव तस्य ज्ञानं भवति इति सर्वत्र प्रथितं वर्तते, कथितं वर्तते, प्रसिद्धं च वर्तते। त्रयश्चत्वारिंशत् कारिका यद्वर्तते ब्रह्मकाण्डस्य तत्रापि कथयति छन्दः वर्तते तत् अकृतकं वर्तते, अर्थात् अनादिः वर्तते। तस्मात् अकृतकं शास्त्रं स्मृतिं च सनिबन्धनां पुनः आश्रित्य प्रक्रियाभेदैः तत्र शब्दानाम् अनुशासनम् इत्यादिकं सर्वं तत्र प्रथितं वर्तते। तात्पर्यमिदं वर्तते समेषां एतेषां समेषां तत्र श्लोकानाम् एकं तात्पर्यं वर्तते यत्
शब्द ब्रह्मणः ज्ञानं भविष्यति तदनन्तरं तत्त्वमसि इत्यादि स्वरूपं लक्षणया प्रतिपादितं यत् ब्रह्म वर्तते तस्य ज्ञानं भविष्यति तद ज्ञानानन्तरं तत्र मोक्ष प्राप्ति भविष्यति। अनेन प्रकारेण अत्र प्रयोजनं विषय अधिकारी संबंध प्रयोजनम इति चतुर्विधम अनुबंध चतुष्टयम सिद्ध्यति। अस्तु अग्रे स्व विषयम अनुसरामः प्रकृतम अनुसरामः तदा अत्र प्रथमं प्रथमः यः श्लोकः आगच्छति प्रथमं पद्यं यत् आगच्छति तत् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। अत्र द्विविधं लक्षणम् आचार्यैः यत् प्रतिपादितम्। एकं स्वरूपलक्षणं द्वितीयं तटस्थलक्षणं। स्वरूपलक्षणं किं? स्वरूपे लक्षणम् इत्युक्ते लक्ष्यते ज्ञायते अनेन इति लक्षणम्। येन ज्ञानं भवति तत् लक्षणं भवति। तो स्वरूपलक्षणम् अर्थात् येन स्वरूपेण ब्रह्मणः ज्ञानं भवति तत् स्वरूपलक्षणम्। द्वितीयं यद् वर्तते तत् तटस्थलक्षणं वर्तते। तटस्थलक्षणं किं भवति? तो यावद् लक्ष्यकालम् अनवस्थितत्वे सति व्यावर्तकत्वं तटस्थलक्षणत्वम्। अत्र अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम् इति प्रथमाया अर्धाली वर्तते तस्याम् अर्धाल्यां ब्रह्मणः स्वरूपकथनं वर्तते। अतएव एतत् स्वरूपलक्षणम्। तदनन्तरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः इयम् अर्धाली समागच्छति तस्याम् तत्र अर्धाल्यां ब्रह्मणः तटस्थलक्षणं वर्तते। अर्थात् तत्स्वरूपं तत् लक्षणं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः एतत् लक्षणं सर्वदैव ब्रह्मणि न प्राप्यते। ब्रह्मणः सर्वदैव एतत् स्वरूपं न भवति। प्रलयावस्थायाम् अथवा तुरीय चैतन्यं यद् वर्तते विशुद्धं यद् ब्रह्म वर्तते तत्र किमपि एतादृशं न प्राप्यते। अतएव एतत् लक्षणं यावद् लक्ष्यकालम् अनवस्थितत्वे सति अत्र लक्ष्यं वर्तते ब्रह्म इति लक्षणं वर्तते विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः यतः जगतः प्रक्रिया विवर्तते इति लक्षणं वर्तते लक्ष्यं ब्रह्म वर्तते सर्वदैव ब्रह्मणि इदं लक्षणं न संप्राप्यते। प्रलयावस्थायाम् अथवा विशुद्ध चैतन्यं यत् तुरीयं चैतन्यं वर्तते तत्र इदं लक्षणं न प्राप्यते। अतएव एतल्लक्षणं यद् वर्तते तल्लक्षणं तटस्थलक्षणं वर्तते। अस्तु प्रथमम् अनादिनिधनं ब्रह्म स्वरूपलक्षण विषये चर्चयामः। अनादिनिधनं ब्रह्म आदिः मूलकारणं निधनम् इत्युक्ते अभावः। तो आदिः अर्थात् आदिः इत्यस्य तात्पर्यं किं प्राग्भाव प्रतियोगी इत्यपि अंगीकुर्मः। तो प्राग्भाव प्रतियोगी आदिः निधनं ध्वंस प्रतियोगी निधनं प्राग्भाव प्रतियोगी आदिः। आदिश्च निधनञ्च इति आदिनिधने न विद्यते आदिनिधने यस्य तत् अनादिनिधनम्। अर्थात
प्राग भाव प्रतियोगी न विद्यते। तथैव निधनम इत्युक्ते ध्वंस प्रतियोगी अपि न वर्तते। तदा प्राग भावा प्रतियोगित्वे सति ध्वंसा प्रतियोगित्वम इति प्रथमं लक्षणं समागच्छति। अनादि निधनम इति अर्थात यस्य विनाशः यस्य तत्र यः प्रादुर्भूतो न भवति, यः विनाशशाली न भवति, तत् स्वरूपं यद् वर्तते तद् ब्रह्मणः स्वरूपं वर्तते। अनादि निधनम ब्रह्म एतत्तु किं विशेष्य पदं वर्तते। शब्द तत्वम, शब्द एव तत्वम, शब्द तत्वम, तत्वम ब्रह्मणि याथार्थम। तो ब्रह्मणः यत् याथार्थ्यं वर्तते तदेव तत्व पदेन गृह्यते। अर्थात तत् ब्रह्म कीदृशं वर्तते, शब्द स्वरूपमेव वर्तते, शब्दात्मकम एव ब्रह्म वर्तते। शब्द तत्वम यत् अक्षरम, अत्र नक्षरतीति अक्षरम यदि इदम अंगीकुर्मश्चेत् अनादिनिधनम इत्यत्र विनाशरहितः इति अर्थः अनिधन इति पदस्य समागतः वर्तते। अतएव अक्षरम इत्यस्यापि अयमेव अर्थ आगमिष्यति। नक्षरति इति अक्षरम तेन किं भवति, तेन किं भविष्यति, तदा तत्र दिरुक्तापत्तिः आगमिष्यति। पूर्वमेव अनिधनत्वं तत्र ब्रह्मणि सम्पादितं वर्तते अनादिनिधनम् इति पदेन, तदा पुनः अक्षरम् इति पदस्य का आवश्यकता। अतएव अक्षरम् इत्यस्य अर्थः व्यापकः इति वर्तते। अर्थात यत् व्यापकं ब्रह्म वर्तते तदेव शब्द ब्रह्म वर्तते। त एतत् स्वरूप कथनम, अर्थात अनादिनिधनम शब्द तत्वम अक्षरम यत् ब्रह्म वर्तते, एतत् ब्रह्मणः स्वरूप कथनम। इदानीं तस्य ब्रह्मणः अयं प्रपञ्चः यः वर्तते तद् विषये वदति विवर्तते। विवर्तते इत्यस्य नैकविधाः अर्थाः प्रसिद्धाः वर्तन्ते। विवर्तते प्रथमं काव्यं यदि पश्यामः चेत् विवर्त विषये तत्र कविः आचार्यः भवभूतिः वदति एको रसः करुण एव निमित्त भेदात् भिन्नः पृथक् पृथक् इवाश्रयते विवर्तान् आवर्त बुध बुध तरंगमयो विकारान् अम्बो यथा सलिलमेव हि तत् समस्तम्। तो अम्भः यथा सलिलम एव हि समस्तम् आवर्त बुद्बुदः यः वर्तते स एव किं वर्तते, विवर्तः वर्तते। अतः यथा बुद्बुदः यः भवति जले बुद्बुदः यः वर्तते सः जलातिरिक्तः नास्ति, तथैव विवर्तः यः पदार्थः भवति सः तदतिरिक्तः न भवति। इदं तत्र स्वरूपकथनं काव्ये आचार्येण भवभूतिना निगद्यते। पुनः अग्रे अतत्त्वतोऽन्यथा प्रथा विवर्त इत्युदीरितः, सतत्त्वतोऽन्यथा प्रथा विकार इत्युदीरितः। तो विकारः विवर्तश्च द्विविधः पदार्थः तत्र प्रसिद्धः वर्तते। तो विवर्तो नाम अतत्त्वतोऽन्यथा प्रथा विवर्त इत्युदीरितः। यथा यथा रज्जौ
सर्पस्य भ्रांतिः यद्वर्तते तद्विवर्तः वर्तते। सुक्तौ रजत भ्रांतिः एतत् विवर्तः वर्तते। तथैव सतत्वतोऽन्यथा प्रथा विकार इत्युदीरितः यत्र वस्तुतः भेदः वर्तते कार्यात् कारणे वस्तुतः भेदः वर्तते तत्र विवर्तः वर्तते यथा दुग्धस्य दधीति एतत् एकं स्वरूपं वर्तते। तथैव आगच्छति समसत्ताक कार्यापत्तिः विवर्तः समसत्ताक कार्यापत्तिः परिणामः विषमसत्ताक कार्यापत्तिः विवर्तः इति। तो समसत्ताक कार्यापत्तिः इति यद्वर्तते तत् परिणामः वर्तते। विषमसत्ताक कार्यापत्तिः यः वर्तते सः विवर्तः वर्तते। त्रिविधा सत्ता वेदांतादि शास्त्रेषु अतीव प्रसिद्धा वर्तते। प्रातिभाषिक सत्ता, व्यवहारिक सत्ता, पारमार्थिक सत्ता। यस्यां सत्तायां तत्र रज्जौ सर्पभ्रांतिः भवति, तस्यामेव सत्तायां तत्र सर्प प्रतीतिर्न भवति। तत्र प्रातिभाषिक या सत्ता वर्तते तस्यां प्रातिभाषिक सत्तायां रज्जौ सर्पस्य भ्रांतिः भवति। व्यवहारिक सत्तायां रज्जौ सर्पस्य भ्रांतिः न भवति अपितु रज्जौ रज्जुस्वरूपम् आगच्छति। अतएव विषमसत्ताक कार्यापत्तिः एतत् विवर्तः वर्तते। समसत्ताक कार्यापत्तिः एतत् परिणामः यथा दुग्धस्य दधि व्यवहार दशायामेव दुग्धस्य दधि अयं परिणामः आगच्छति। व्यवहारिक सत्तायां दुग्धमपि व्यवहारिक सत्तायां तस्य यत् परिणामः वर्तते दधि तदपि व्यवहारिक सत्तायां वर्तते। अतएव समसत्ताक कार्यापत्तिः परिणामः वर्तते, विषमसत्ताक कार्यापत्तिः विवर्तः वर्तते। तथैव सोपज्ञवृत्तौ अयम् आचार्यः वदति एकस्य तत्त्वात् अप्रच्युतस्य असति अविभक्त अन्य रूपोपग्राहिता विवर्तः। एकस्य तत्त्वात् अप्रच्युतस्य, अप्रच्युतस्य इत्युक्ते अभिन्नस्य, तो एकस्य ब्रह्मणः तत्त्वात् वस्तुतत्वात् वस्तुतः यत् स्वरूपं वर्तते तो एकस्य तत्त्वात् अप्रच्युतस्य अभिन्नस्य असति अविभक्त, विभक्तिः नास्ति, विभाजनं नास्ति, असति अविभक्त अन्य रूपोपग्राहिता, परंतु अन्य रूपेण तस्य ग्रहणं भवति, अन्य रूपेण तस्य प्रतीतिः भवति चेत् तत् विवर्तः वर्तते। तो एकस्य तत्त्वात् अप्रच्युतस्य असति अविभक्त अन्य रूपोपग्राहिता विवर्तः अनेन प्रकारेण विवर्तस्वरूपम् आगच्छति। एतत् सर्वं संहृत्य यदि विचारयामश्चेत् अयं तत्र निष्कर्षः आगच्छति, इदं तत्त्वम् आगच्छति यत् वस्तुतः यत्र कार्यात् कारणे भेदः नास्ति अपितु कदाचित् भ्रांतिवशात् उभयोर्मध्ये भेदं पश्यामश्चेत् विवर्तः। वस्तुतः यदि कार्यात् कारणे भेदः वर्तते, यथा दुग्धस्य यत् दधि इत्यस्य यत् कारणं दुग्धं वर्तते तत्र भेदः वर्तते, तत् परिणामः भवति। तो अयं तत्र इदं जगत् तस्य ब्रह्मणः
परिणामः नास्ति, विवर्तः वर्तते, तत्स्वरूपमेव वर्तते। घटपटादि रूपेण कथम अवलोक्यते चेत एतत् अज्ञान वशात् अवलोक्यते। अग्रे सर्वं स्वरूपं कथयिष्यन्ति यत् कालशक्ति महिम्ना भिन्न भिन्न स्वरूपम आगच्छति। अतएव घटपटादि रूपेण जगत यत् तत्र जगतः स्वरूपं वर्तते तत्स्वरूपम आगच्छति, परंतु वस्तुतः तत् ब्रह्म स्वरूपमेव। अज्ञानाच्छादिता बुद्धिः तत् घटपटादि रूपात्मकं पश्यति, परंतु वस्तुतः यदि ज्ञानं भवेत्, तत्त्वज्ञानं भवेत्, तदा छिद्यते हृदय ग्रंथि, भिद्यन्ते सर्व संशया, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। तो अनेन प्रकारेण सः यदि अज्ञानाच्छादिता बुद्धिः निवृत्ता भवति चेत् उभयोर्मध्ये एकं स्वरूपं पश्यामः। यथा अंधकारमये काले तत्र रज्जौ सर्पं पश्यामः, परंतु यदि प्रकाशः भवति चेत् एकमेव स्वरूपं पश्यामः, अर्थात केवलं रज्जु स्वरूपं पश्यामः। तथैव अत्रापि जगत रूपं यत् घटपटात्मकं जगत रूपं वर्तते तद रूपं पश्यामः अज्ञानाच्छादिता बुद्धि कारणया। यदि तत्र तत्त्वज्ञानं भवति तदा एकमेव स्वरूपं पश्यामः, तत्स्वरूपं शब्द ब्रह्म स्वरूपं भवति, एतदतिरिक्तं किमपि न भवति। अस्तु, तो विवर्तते अर्थभावेन घटपटादि रूपेण प्रक्रिया प्रथम उत्पत्ति जगतः, अर्थात जगतः प्रक्रिया प्रथम उत्पत्ति घटपटादि रूपेण विवर्त कारणात् पश्यामः। विवर्त कारणात् तत्र अंगीकुर्मः, तत्र साक्षात्कारं कुर्मः, एतत् आगच्छति। अत्र गुरुचरणैरुक्तं वेदांत शास्त्रस्य ब्रह्मणस्वरूपं यद्वर्तते तद्ब्रह्मणस्वरूपं वैयाकरणैः प्रतिपादितं यत् ब्रह्मणस्वरूपं वर्तते तदेव, अर्थात तयोर्मध्ये अतीव सामीप्यं वर्तते। अतएव जन्मादि अस्य यतः इति प्रथमं शास्त्रं प्रथमं सूत्रं तत्र भगवता व्यासेनोक्तम्। अत्रापि पश्यतु प्रक्रिया जगतः यतः। प्रथमं तत्र वाक्यं तत्र त्रीणि पदानि वर्तन्ते। जन्मादि अस्य यतः, जन्मादि इति प्रथमान्तं पदं, प्रक्रिया अत्रापि प्रथमान्तं पदं, जगतः द्वितीयं तत्र अस्य इति षष्ठ्यन्तं पदं, द्वितीयं षष्ठ्यन्तं पदं, तथैव अत्रापि जगतः इति द्वितीयं यत् पदं वर्तते तत् षष्ठ्यन्तं पदं, यतः तत्रापि तसिल प्रत्यांतं सप्तम तत्र सार्वविभक्तिकः तसिल भवति। अत्र सप्तमी अर्थात यस्मिन्, तो यस्मिन् इति यतः, तो यथा अत्र यतः इति पदं वर्तते तथैव तत्रापि जन्माद्यस्य यतः इत्यत्रापि यतः इति पदं वर्तते। उभयोर्मध्ये एतादृशं साम्यं वर्तते। अतएव शब्द ब्रह्मणः यत् स्वरूप अतः ब्रह्मणः यत् स्वरूपं वेदांत शास्त्रेण प्रतिपादितं तदेव स्वरूपं तत्र वैयाकरणैः अपि प्रतिपाद्यते। अस्तु, अद्य अत्रैव विरमामः। भवन्तः सर्वे आगच्छन्तु, अस्माकमपि तत्र किम् एकं तत्र चर्चायाम् एकं भिन्नं
तत्र विशिष्टां शक्तिं वयमपि अनुभवामः यत् नैके जनाः चर्चायां तत्र मया सह सम्बद्धाः वर्तन्ते इति ज्ञात्वा बहु तत्र एकं ऊर्जास्वरूपं नीत्वा चर्चा भवति। अतः एतद्विषये अहं तत्र निवेदयामि यत् 8 वयं सर्वे मिलित्वा पुनः प्रतिदिनं अस्मिन् विषये यावत् तत्र यथा ज्ञानं चर्चयामः। अस्तु, समेषां हार्दिकं स्वागतं, प्रणमामः, नमो नमः।